नमः शिवाय स्तोत्रम् नमस्तुभ्यं भगवते शङ्कराय महात्मने जगदुत्पत्तिविनाशानां हेतवे मोक्षहेतवे सर्वदेवादिदेवाय पार्वतीपतये नमः ऋषियोगिमुनीन्द्राणां त्वमेव परमागतिः ब्रह्माण्ड देव दयालूनां त्वमग्रणिः अत ए पीतं त्वया हालाहलं विषं महादेव चन्द्रालङ्कृतमस्तक परमेश्वर मां पाहि भयं वारय वारय सर्वपापं प्रशमय सर्वतापं निवारय दुःखं हर हरा शेषं मृत्युं विद्रावय द्रुतं स्तुतिं कर्तु न मे शक्तिस्तव वाक्त्यगोचर देहि सत्सङ्गतिम्ब कि निश्चलं त्वयि शङ्कर परिहर सर्वशत्रून् विनाशय दारिद्रं हर सर्वेश सर्वान् कामान् प्रपूरय मुखे नाम दृशरूपं हृदये त्वत्पदाम्बुजं मम स्तुते नमः साम्ब प्रसन्नो भव सर्वदा त्वदर्शनविधिं जाने न भक्तिस्त्वयिमे हृदि अथाप्यनुग्रहाणेश केवलं दययोद्धर